अचिंत्या व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् ब्रह्मा तस्मै श्री गुरुवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम श्री राम जय राम श्री राम जय राम जय राम श्री राम जय राम। अयि भौमित्राणि अस्माकं चर्चा सूर्य सिद्धान्तस्य स्पष्टाधिकारे प्रचलति। सूर्य सिद्धान्ते स्पष्टाधिकारे स्पष्टग्रहाणां साधन प्रक्रिया अत्र उच्यन्ते। एतस्यां प्रक्रियायां मन्दफल शीघ्रफल साधनं तत्र अयस्मिन् दिने तस्मिन् विषये किञ्चित् उक्तं। यदि सर्वादौ फलं किं भवति तस्य प्रयोजनं किं भवति का आवश्यकता फलस्य कुत्र भवति फलस्य संभावना कुत्र फलस्य असंभावना कुत्र वर्तते फल फल यदि नास्ति तदा ग्रहस्य स्थितिः कियत् भवति एते बहवः प्रश्नाः तत्र समुदेति अस्मिन्नेव प्रसंगे। अयि भौमित्राणि सर्वादौ किं नाम मन्दफलम् इति किं नाम मन्दफलम् मन्दफलं भवति मन्दफलं किं भवति इति प्रश्नः। तदा एतस्मिन् विषये उच्यते ग्रहाः प्रतिवृत्ते भ्रमन्ति सर्वे ग्रहाः प्रतिवृत्ते भ्रमन्ति स्वस्व प्रतिवृत्ते मन्दप्रतिवृत्ते भ्रमन्ति। मन्दप्रतिवृत्ते ग्रहस्थानम् इत्यत्र भवति तत् वास्तविकं स्थानं। यतोहि प्रतिवृत्तं नाम ग्रहविमण्डलवृत्तं ग्रहविमण्डलवृत्ते ग्रह यत्र अस्ति तत्र भवति वास्तविकग्रहस्थानं। यत्र वास्तविकग्रहस्य स्थानं भवति वास्तविकग्रहस्य स्थानं यत्र अस्ति मन्दप्रतिवृत्ते तस्य आधारेणैव गणना करणीया। यतोहि सूर्यः क्रांतिवृत्ते भ्रमति इति अस्माभिः कल्पितं। वस्तुतः सूर्यः क्रांतिवृत्ते न भ्रमति राशिचक्रे न भ्रमति नक्षत्रचक्रे न भ्रमति। सूर्यः तु स्वकक्षायां भ्रमति परन्तु स्वकक्षा सूर्यस्य यत्र यस्यां दिशि गम्यमाना वर्तते ततः एव क्रांतिवृत्तं गच्छति निस्सरति वा। अतः सूर्यः क्रांतिवृत्ते भ्रमति इति अस्माभिः कल्प्यते उच्यते वा। वस्तुतः यदि सूर्यः क्रांतिवृत्ते भ्रमति तदा भवति चेत् तदा मन्दफलस्य संस्कारः कथं भवति। मन्दफलस्य संस्कारस्य आवश्यकता एव नास्ति। सूर्यः क्रांतिवृत्ते न भ्रमति स्वकक्षायां भ्रमति अनेनैव कारणेन तत्र मन्दफलसंस्कारः सूर्यस्य कृते अपि अपेक्षितः। तत्र किं भवति मन्दफलं तत्र सर्वादौ मन्दप्रतिवृत्तं जानन्ति। मन्दप्रतिवृत्तं किं भवति यस्मिन् वृत्ते ग्रहस्य वास्तविक स्थितिः वर्तते यस्मिन् वृत्ते मन्दप्रतिवृत्ते ग्रहस्य वास्तविक स्थितिः यत्र भवति तत्र भवति ग्रहस्थानं वास्तविकग्रहस्थानं। परन्तु गणनायाः कृते विमण्डलं नापेक्षितं। गणनायाः कृते क्रांतिवृत्तमेव अपेक्षितम्। अतः भूकेन्द्रे उपविश्य ततः गम्यमानं सूत्रं भूकेन्द्रात् ग्रहं यावत् गम्यमानं या रेखा भवति सा रेखा भवति करणरेखा करणरूपात्मकं रेखा।
वसन्तवृत्तानि भूकेन्द्रात् ग्रहस्थानं पर्यन्तं यत्र अस्माभिः गम्यते, यत्र ग्रहस्थानं भवति, वास्तविक ग्रहस्थानं भवति प्रतिवित्ते तस्यैव संज्ञा भवति। वास्तविक ग्रह स्पष्ट वास्तविक ग्रह भवति यदि तद सूत्रं ग्रहात् मन्दपतिवृत्तं ग्रहं यावत् यत् सूत्रं तत्र कृतं तत् सूत्रं क्रान्तिवित्ते यत्र लगति, क्रान्तिवित्ते यत्र लगति तत्र भवति, क्रांतिवित्ते यत्र लगति तत्र भवति क्रांतिवित्तीय ग्रहस्थानं। वस्तुतः मन्दपतिवित्ते वास्तविक ग्रहस्य स्थानं, क्रांतिवित्ते तस्य वास्तविक ग्रहस्य वेदसूत्रं यत्र स्पर्शति क्रांतिवित्ते तत्र भवति वास्तविक ग्रहस्य स्थानं। वास्तविक ग्रहस्य नाम स्पष्ट ग्रहस्य स्थानं। वास्तविक ग्रह स्पष्ट ग्रहयोः मध्ये अपि अन्तरं भवति। वास्तविक ग्रह भवति मन्दपतिवित्ते, वास्तविक ग्रह मन्दपतिवित्ते भवति, परन्तु स्पष्ट ग्रह क्रांतिवित्ते एव। यतो हि क्रांतिवित्ते ग्रहाणां सञ्चलनं भवति इति अस्माभिः कल्पितं, कल्पनाद्वारा प्राप्तम्। अतः गणनायाः कृते क्रांतिवित्तमेव अपेक्षितम्। यतो हि ये केऽपि सिद्धान्ताः सिद्धान्त ज्योतिषे पठिताः, उक्ताः, प्रतिपादिताः वा वर्तन्ते तेषां समेषां स्थापनं यथा शास्त्रे उक्तं तद्वत् कर्तव्यम्। अतः सूर्यादि सर्वे ग्रहाः स्वस्वकक्षायां भ्रमन्ति इति सर्वादौ। तथा सूर्यक्रान्तिवित्ते न भ्रमति परन्तु क्रान्तिवित्ते भ्रमति इति अस्माभिः गणना क्रियते। क्रान्तिवित्तस्य केन्द्रं भूकेन्द्रम् अस्ति। क्रान्तिवित्तं यतः गच्छति ततः एव भूपरिधिः गच्छति। अतः भूपरिधिः क्रान्तिवित्तस्य एव परिधिः भवति। अतः तेन किं ज्ञायते, तेन ज्ञायते यत् ग्रहाणां स्पष्टीकरण प्रक्रियायां केचन एव संस्काराः क्रियमाणाः अपेक्षिताः वा भवन्ति। अत्र पुनः एकवारं पश्यन्तु मित्राणि। वास्तविक ग्रहस्य स्थानं भवति मन्दपतिवित्ते, मन्दपतिवित्ते वास्तविक ग्रहस्य स्थानं भवति, परन्तु भूकेन्द्रात् क्रान्तिवित्तीय ग्रहं यावत् यद् सूत्रं भवति तद् सूत्रं क्रान्तिवित्ते यत्र स्पर्शते तत्र भवति स्पष्ट ग्रहस्य स्थानं। तत्र भवति स्पष्ट ग्रहस्य स्थानं। वास्तविक ग्रहस्य स्थानं भवति मन्दपतिवित्ते, परन्तु स्पष्ट ग्रहस्य स्थानं भवति क्रान्तिवित्ते एव। परन्तु स्पष्ट ग्रह यत्र भवति तस्य साक्षात् कथं ज्ञानं भवितुमर्हति। अतः तस्य कृते जलराशिकल्पातः अत्र साधितः, प्रकाशितः, उद्बोधितः सूर्यांशपुरुषेण। तथा तस्मिन् विषये किम् उच्यते, गणितागत आगत ग्रह नाम मध्यम ग्रह। यदि मध्यम ग्रह अस्ति तदा स्पष्ट ग्रहस्य दक्षिणं गच्छते एव। अतः मन्दफल साधनस्य सिद्ध्यर्थं किं किं कृतं, किं किं सम्पादितं, तदा एतस्मिन् विषये उच्यते यत् सूर्यः क्रान्तिवित्ते भ्रमणं न करोति तदापि भ्रमणं क्रान्तिवित्ते गण्यते। तेनैव तस्य कृते अपि मन्दफलसंस्कारः क्रियते। मन्दफलस्य ज्ञानाय सर्वादौ मध्यमग्रहस्य साधनं। मध्यमग्रहः भवति सृष्ट्यादितः अद्यावधि पर्यन्तं सावन्दिनानां समूहो यदा भवति, सावन्दिनानां संख्या यदा भवति तस्य गुणनं क्रियते। तेन एव तस्य गुणनं प्रक्रिया भवति। तत्र काचन प्रक्रिया भवति। क्रान्तिवित्ते ग्रहस्थानं यथा भवति ततः एव ग्रहाणां गणना भवति। यतो हि तत्र किञ्चित् अवशेषेण लभ्यते। अवशेषेण नाम
तर्हि यानि यानि वस्तूनि अपेक्षितानि भवन्ति सूर्यस्य साधनाय, तानि सर्वाणि एव अत्र उपस्थापितानि वर्तन्ते। तर्हि चाप, डी, चांदा, स्केल, पेंसिल इत्यादि यानि साधनानि वर्तन्ते चित्र निर्माणाय, क्रांतिवृत्तस्य चित्र निर्माणाय, तानि सर्वाणि एव उपयुज्यमानानि भवन्ति। अतः तत्र यदि यदि सूर्य सिद्धान्तस्य स्पष्टाधिकारस्य ज्ञानं क्रियते, तदा मध्यम ग्रहाणां समीचीना व्यवस्थां दृष्ट्वा अन्ये ये ग्रहाः वर्तन्ते तेषां व्यवस्था दर्शनीया। अतः अत्र कश्चन क्रमः अत्र निर्धारितः। स क्रमः भवति मंदफल मंदफल सर्वादौ। मंदफल कथं भवति, कुत्र भवति, तस्य ज्ञानाय सर्वादौ मध्यम ग्रह गण्यते, मध्यम ग्रह ज्ञायते। मध्यम ग्रह के भवति सृष्टियादितः अद्यावधि पर्यन्तं मध्यम ग्रहाः सन्ति। सृष्टियादितः अद्यावधि पर्यन्तं मध्यम ग्रहाणां स्थितिः वर्तते। सृष्टियादितः अद्यावधि पर्यन्तं मध्यम ग्रहाणां स्थितिः वर्तते। परन्तु स्पष्टग्रहः तथा नास्ति। स्पष्टग्रहः भवति भूकेन्द्रात् वास्तविक ग्रह पर्यन्तं, भूकेन्द्रात् वास्तविक ग्रह पर्यन्तं सूत्रमत्र अस्माभिः क्रियते। तद् सूत्रं क्रांतिवृत्ते यत्र स्पर्शति, तद् सूत्रं क्रांतिवृत्ते यत्र स्पर्शति तत्रैव भवति स्पष्टग्रहस्य स्थानं। तदा यदा स्पष्टग्रह मध्यम ग्रहयोः अन्तरं भवति, स्पष्टग्रह मध्यम ग्रहयोः यदा अन्तरं भवति क्रांतिवृत्ते, तावदेव भवति मंदफलम्। पुनः एकवारं मध्यम ग्रह भवति गणितागत आगत ग्रह, अहर्गण अनुपातेन आनीतः ग्रह भवति मध्यम ग्रह। स्पष्ट ग्रह कः, भूकेन्द्रात् वास्तविक ग्रहं यावत्, प्रतिवित्तीय वास्तविक ग्रहं यावत् यत् सूत्रं क्रियते तद् सूत्रं क्रांतिवृत्ते यत्र स्पर्शति तत्र भवति स्पष्ट ग्रहस्य स्थानम्। अतः स्पष्ट ग्रहस्य स्थानं यत्र अस्ति ततः यावत् अग्रे पृष्ठे वा यदि ग्रह स्यात् तदा यावत् अधिकं भवति स्पष्ट ग्रहात् मध्यम ग्रह वा यावत् न्यूनं भवति तदा तावदेव संस्कारः तत्र क्रियमाणं भवति। कुत्रचित् योगः क्रियते, कुत्रचित् वियोगः अपि क्रियते। यत्र कुत्र योगः कुत्र वियोगः क्रियते, एतस्मिन् विषये बहु सूक्ष्मतया चिन्तनं कर्तव्यम्। यदि सूक्ष्मतया चिन्तनं न कुर्मः तदा तत्सम्बन्धी सम्यक् ज्ञानं कदापि भवितुं नार्हति। अतः सर्वादौ संस्काराः कथं भवन्ति तेषां ज्ञानम् अवश्यमेव भवति, कर्तव्यं वा। ततः पश्चात् ये ये ग्रह स्पष्टाः अस्माभिः कृता, तेषां योगं, तेषां व्यवहारिकी उपयोगिता अस्ति न वा। यदि ये विषयाः अस्माभिः साधनीयाः वर्तन्ते तेषां व्यवहारिक उपयोगिता नास्ति तदा अस्माकं पठनस्य प्रयोजनं न सिद्धयति। अतः यदि पठितुम् इच्छति चेत् तदा षड्दशा तो ज्ञायते एव। वस्तुतः 7, 8, 9, 10 वा दशाः अत्र श्रूयमाणाः वर्तन्ते। ये सङ्गीतशास्त्रम् इत्यादिकं जानन्ति तेषां कृते स एव अवसरः। परन्तु अस्माकं सदृशानां केवल सामान्य ज्ञानं भवति चेत् तदेव अस्मासु उपकारं भवति। अयि भौमित्राणि, मध्यम ग्रह भवति स्पष्ट ग्रह भवति, अनयोः अन्तं भवति फलं। मंदफलं शीघ्रफलं वा तस्यैव नाम ग्रहणं तत्र क्रियते। यदि मध्यमा स्थिति ज्ञानाय यह भागः राष्ट्रंशकला विकलात्मक रूपेण स एव भागः यदि गण्यते तदा मम दृष्ट्या दोषः नास्ति।
अत्र मध्यम ग्रह स्पष्टग्रहयोः यावत् अन्तरं भवति तावदेव अन्तरं भवति फलं मन्दफलं वा। अतः तावदन्तरं शीघ्रतया तस्य अन्तरस्य ज्ञानं भवेत्। यतोहि अन्तरस्य ज्ञानं भवति चेत् तदा स्पष्टाधिकारस्य परिवर्तनं। यतोहि स्पष्टाधिकारे केवल कृष्णपेषणं न क्रियन्ते मित्राणि। अत्र केवल पिष्टपेषणं न भवति मित्राणि। अत्र केवल गणित प्रक्रिया द्वारा एव तेषां ज्ञानम् अस्माभिः क्रियते प्राप्यते। तर्हि यदि स्पष्टग्रहाणां ज्ञानं यदि प्राप्यते चेत् तदा को लाभः इति अपि प्रश्नः। यदि स्पष्टग्रहाणां स्थितिः अस्माभिः ज्ञाता तदा तस्य आधारेण अस्माभिः फलादेशः प्राप्तुं शक्नुमः। यतोहि भास्कराचार्येण साक्षात् उक्तं यात्रा विवाहोत्पदातकादौ एतैः स्फुटिदेव फलस्फुरत्वं स्यात्रोच्यते तेन नवश्चराणां स्फुटक्रियाकिनितज्ञगत्याम्। तर्हि यात्रा विवाहोत्पदातकादि तत्र एतेषु कर्मेषु स्पष्टग्रहाणाम् आधारेणैव स्पष्टफलादेशः भवितुमर्हन्ति। नामकरणं यदा भवति तदा यत्र यत्र शास्त्रस्य इष्टं वर्तते यदि गणनायाः शुद्धता भवति चेत् तदा शास्त्रे पाठवं भवति। यतोहि गुरुभिः यत्किमपि प्रबोधितं वर्तते तस्य सारसंग्रहं तु स्वीकरणीयमेव। यथा गुरुभिः न उद्बोधितं यस्मिन् विषये तम अपि गुरु पर्यच्छन्ति। अतः अत्र मध्यमाधिकारे मध्यमग्रहाणां साधनं सर्वादौ तदा स्पष्टग्रहाणां तेन अत्र संस्कारः स्टॉप स्टॉप यथा यथा भगवत इच्छया शिक्षा अस्ति तद्वत् कुर्मः। ताहे विधि राखे राम ताहे विधि रहिए। इतरेषां कृते क्लेशाय भवति खलु भवता यदा अन्य अत्र यदा मध्यमग्रहाः ये भवन्ति तेषाम् आधारेण फलादेशः कदापि भवितुं नार्हति। यतोहि मध्यमग्रहाः तु यन्त्रवत् साधिता भवन्ति। प्रत्येकस्मिन् दिवसे अनुपातेन मध्यमग्रहाणां स्थितिः अस्माभिः ज्ञायते। यदा मध्यमग्रहाः अस्माभिः साधिताः ते मध्यमग्रहाः वास्तविकाः स्पष्टाः न भवन्ति। तेषां स्पष्टीकरणं कर्तव्यं। तेषां स्पष्टीकरणं कथं भवेत्? तदा तस्यां प्रक्रियायां सर्वादौ मध्यमग्रहः साधनीया वा। तदनन्तरं स्पष्टग्रहः दर्शनीया। स्पष्टग्रहः कथं दृश्यते? स्पष्टग्रहाणां दर्शनं कथं भवति? स्पष्टग्रहाणां दर्शनं भवति यदा भूकेन्द्रात् मनपतिवित्तीय ग्रह पर्यन्तं यदा सूत्रं क्रियते तद सूत्रं भवति मंदप्रतिवित्तीय ग्रह सूत्रम्। मंदप्रतिवित्तीय ग्रह सूत्रं तत्र भवति। यदि भूकेन्द्रात् ग्रहं यावत् मंदप्रतिवित्तीय ग्रहं यावत् यदा सूत्रं क्रियते तद सूत्रं यद् वर्तते तद सूत्रं यत्र क्रान्तिवित्ते स्पर्शति तत्र भवति स्पष्टग्रह। अतः स्पष्टग्रह मध्यमग्रहीयोः अन्तरं सर्वादौ कर्तव्यम्। यदि मध्यमग्रह स्पष्टग्रहीयोः अन्तरं क्रियते चेत् यावदन्तरं भवति तावदेव भवति फलं मन्दफलं वा।
यदि मन्दप्रतिवित्ते पश्यामः तदा मन्दफलं, शीघ्रप्रतिवित्ते पश्यामः तदा शीघ्रफलं लभ्यते। अयि भो मित्राणि, मन्दफलं शीघ्रफलं च एतस्य ज्ञानं सर्वादौ क्रियते। यदि मन्दफलस्य ज्ञानं भवति चेत् तदा ग्रहाणां मन्दा स्थितिः, मन्दतरा स्थितिः कथं तस्य ज्ञानं भवति मित्राणि। अतः किं क्रियते, गणितप्रक्रिया क्रियते। सर्वादौ मध्यमग्रहः उत्तरस्ति, तस्य ज्ञानं, तदनन्तर मध्यमग्रहस्य साधनं गणितद्वारा अपि प्राप्तुं शक्नुमः। परन्तु मध्यमग्रहाणां साधनं तु कृतं, परन्तु ते ग्रहाः फलादेशयोग्याः न भवन्ति। फलादेशयोग्याः ते भवेयुः इति धिया एव संस्काराः विधीयमानाः वर्तन्ते। तेषां सम्यक्तया ज्ञानं कृत्वा एव तेषां प्रयोगः भवितुमर्हति। अयि भो मित्राणि, मध्यमग्रहः स्पष्टग्रहयोः यावदन्तरं भवति मन्दफलरूपेण, तस्य अन्तरस्य प्रयोगः अत्र किं भवति, यावत् अन्तरं मन्दप्रतिवित्तीयग्रहः वा स्पष्टग्रहः, अनयोः मध्ये यथा अन्तरं भवति, यथान्तरं किमर्थं, यतोहि ये ये शीघ्रप्रतिवित्तीय शीघ्रोच्चद्वारा अस्माभिः प्राप्यते, तेषां संज्ञा भवति शीघ्रप्रतिवित्तीय आधारित संज्ञा। परन्तु मन्दप्रतिवित्ते तथा नास्ति। मन्दप्रतिवित्ते किं भवति, कथं ज्ञायते मन्दप्रतिवित्ते? मन्दप्रतिवित्तस्य ज्ञानाय ग्रहविमण्डलं ज्ञायते। क्रांतिवृत्तात् यावत् दक्षिणोत्तर विक्षेपतुल्यान्तरे ग्रहस्य बिम्बं वर्तते, तस्मिन्नेव बिम्बे ग्रहस्य भ्रमणं भवति। ग्रहस्य भ्रमणं यदा भवति तदा एकस्मिन् स्थाने एव ग्रहस्य भ्रमणं नास्ति। यत्र अद्य अस्ति भ्रमणं, तदा श्वः अन्यत्रैव अस्ति सूर्यस्य भ्रमणकालः। अतः सर्वादौ सूर्यस्य एव गणना कथं साधिता, कथं स्वच्छतां याति, तस्य साधनं सर्वादौ क्रियते। अत्र भागद्वयं मया उपस्थापितं। प्रथमं भागः भवति यदा ग्रहाः प्रकाशिताः न भवन्ति, अर्थात् ये ग्रहाः अप्रकाशिताः भवन्ति, तेषाम् आधारेण तेषां साधनेनैव स्पष्टग्रहस्य साधनं सम्यक्तया भवति। अयि भो मित्राणि, तत्र ग्रहेषु संस्काराः योजनीया वा वियोजनीया इति प्रश्नः समुदेति। यतोहि मध्यमग्रहः स्पष्टग्रहयोः यथा अन्तरं भवति तावदेव भवति फलं। फलतुल्यव्यासार्थेन कृतं वृत्तं नाम भवति, तस्य नाम भवति प्रतिवित्तीय ग्रहस्य स्थानं। तत्र यदि मध्यमग्रहात् स्पष्टग्रहः अग्रे भवति, मध्यमग्रहात् स्पष्टग्रहः यदि अग्रे भवति, यावत् अधिकं भवति तावदेव अन्तरमत्र क्रियते। पुनः एकवारं, मध्यग्रहात् यावत् अग्रे स्पष्टग्रहः भवति तावदेव अन्तरम् अत्र मध्यमग्रहे योजनीयम्। परन्तु ततः विपरीतं यदि भवति, विपरीतं नाम यदि मध्यग्रहात् यावत् अंतरे पृष्ठे ग्रहः भवति, स्पष्टग्रहः भवति, तावदेव अन्तरम् अत्र क्रियन्ते, तावदेव योगः अत्र क्रियते, तेन एव स्पष्टग्रहस्य स्थितिः भवति। अतः अनेन प्रकारेण स्पष्टग्रहाणां प्रक्रिया, साधन प्रक्रिया अत्र उक्ता।
अत्र वैशिष्ट्यं किं वर्तते, वैशिष्ट्यं वर्तते यदि ग्रह मंदोच्च तुल्य स्यात् मध्यम ग्रह तदा तस्य साधनं कथं भवेत्? रिपुदमन जी बता सकते हो? बोलो, अनम्यूट करो पहले, जी गुरुदेव। बोलिए। अ, यदि मध्यम ग्रह तुल्य यदि हो गया मध्यम ग्रह, तो क्या करेंगे? उच्च तुल्य यदि मध्यम ग्रह भवेत् तदा किं क्रियताम्, किं क्रियते? केड़ा बोला भाई? पुराना ही हो ये। अरे यदि उच्च तुल्य यदि मध्यम ग्रह भवेत् जी। तदा उच्चः एव मध्यम ग्रह एव उच्चः। हाँ बोला मेरे। न अवगतं वा? जी जी, मध्यम ग्रह उच्च है। यदि मध्यम ग्रह उच्च अस्ति, यदि मध्यम ग्रह उच्च वर्तते, उच्च नामक स्थाने वर्तते, तदा उच्च यथा राशि यस्मिन् राष्ट्रं कलाविकलायाम् उच्चः अस्ति तस्मिन्नेव राष्ट्रे कलाविकलायां यदि ग्रहस्य स्थानमपि स्यात् तदा ग्रहयुद्धस्य संभावना अस्ति। ग्रहयुद्धं नाम किं? ग्रह समागम नाम किं? ग्रह उदयास्त नाम किं भवति? एते एतेषां त्रयाणां प्रश्नानां वा चतुर्णां प्रश्नानां समाधानं मया उच्यते एव। अत्र यदि उच्चतुल्य मध्यम ग्रह स्यात्, यदि उच्चतुल्य मध्यम ग्रह स्यात्, मुझे बता दो, यदि उच्चतुल्य मध्यम ग्रह स्यात् तदा मध्यम ग्रह स्पष्ट गृहो अंतरमेव नास्ति। तो भाई ऐसा है, उच्च के जितना यदि मध्यम ग्रह हो गया तब जरूरत ही नहीं है कोई संस्कार करने की। तब तो मध्यम ग्रह जितना है उतना ही स्पष्ट ग्रह भी होगा। ये बात बहुत ध्यानपूर्वक जान लीजिए। मध्यम ग्रह तुल्य यदि स्पष्ट ग्रह होगा, हाँ, अब ग्रह युद्ध समागम के विषय में कहते हैं, एतस्मिन् विषये उच्यते ग्रह युद्धम नाम किम, ग्रह समागम नाम किम, उदयास्त नाम किम। ये केऽपि ग्रहाः सन्ति, ते ते सर्वे एव ग्रहाः मध्यम ग्रहाः चुम्बकत्वरूपेण प्रकाशिताः आगताः भवन्ति। सर्वत्रैव मध्यम ग्रह स्पष्ट ग्रहयोः ऐक्यम् ऐक्यं नाम मतैक्यं भवति चेत् तदा तस्य कृते संस्कारः नापेक्षितः। परन्तु यदि मध्यम ग्रह तुल्य नास्ति स्पष्ट ग्रह, तदा अंतरम अधिकम भवति, अंतरम कर्तव्यम। अब देखिए क्या है कि सूर्य क्रांतिवृत्त में घूमता है ऐसा माना, परंतु सूर्य तो क्रांतिवृत्त में घूमता नहीं है। सूर्य तो प्रतिवृत्त में घूमता है या उसका अपना एक भ्रमण मार्ग है, वहां घूमता है। अब जब अपनी कक्षा में बृहस्पति घूमता है, सूर्य घूमता है, बाकी ग्रह घूमते हैं, और बाकी ग्रह भी अपनी अपनी कक्षा में घूमे और घूमते ही हैं, तो उनके घूमने से जो प्रभाव उत्पन्न होगा वह बहुत सकारात्मक होगा। क्योंकि आप इसी यूनिवर्सिटी से पढ़े, जिस जिस स्थान से आप पढ़े उस स्थान का अवशिष्ट होता है। वह कब होगा? जब आप दोनों दोनों जगहों पर शास्त्र एक होने पर भी उस शास्त्र का आलोडन करते हैं, ज्ञान प्राप्त करते हैं।
अस्तु अयि भ्रमित्राणि अद्य अत्यदैव विरम्यते यतो हि निद्रादिव्याः प्रभावः अपि कदाचित् मध्ये मध्ये आगच्छति यतो हि यात्रायां जडता तु भवत्येव श्रान्तोऽस्मि अस्मि इति इति सम्यक्तया वक्तुं न शक्नुमः यतो हि यदा निद्रायाः प्रभावः न भवति तदा तत्र कारणं भवति कर्मः अस्माकं सम्मुखे अस्ति। यदि कर्म सर्वदा अस्माकं सम्मुखे अस्ति चेत् तदा तेषां पालनं यदि क्रियते तदा ग्रहाणां वा येषां दर्शनस्य इच्छा अस्ति तेषां दर्शनं भवत्येव। अस्तु अत्रैव विरम्यते। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति।